सुसमिद्धाय शोषिखे सुसमिद्धायेति सुसमिद्धाय शोषिखे घृतं घृतं तीव्रं तीव्रं जुहोतन जुहोतनेति जुहोतन अग्नये जातवेदसे जातवेदस इति जातवेदसे तन्त्वा त्वा समिदभिः समिदभिरङ्गिराः समिदभिरिति समिदभिः अङ्गिरो घृतेन घृतेन वर्धयामासि वर्धयामासीति वर्धयामासि बृहच्छोच शोचा च जाविष्ठ्य जाविष्ठ्येति जाविष्ठ्य। अग्ने पावक पावकाग्नेऽग्ने पावक रोचिखा रोचिखा पावकाग्नेऽग्ने पावक रोचिखा पावक रोचिखा रोचिखा पावक पावक रोचिखा मन्द्रया मन्द्रया रोचिखा पावक पावक रोचिखा मन्द्रया रोचिखा मन्द्रया मन्द्रया रोचिखा रोचिखा मन्द्रया देव देव मन्द्रया रोचिखा रोचिखा मन्द्रया देव मन्द्रया देव देव मन्द्रया मन्द्रया देव जिह्वया जिह्वया देव मन्द्रया मन्द्रया देव जिह्वया देव जिह्वया जिह्वया देव देव जिह्वया जिह्वयेति जिह्वया ज्या देवान् देवान्ना देवान् बक्षि बक्षि देवान्ना देवान् बक्षि देवान् बक्षि बक्षि देवान् देवान् बक्षि जक्षि जक्षि बक्षि देवान् देवान् बक्षि जक्षि बक्षि जक्षि जक्षि बक्षि बक्षि जक्षि च जक्षि बक्षि बक्षि जक्षि च जक्षि जक्षि च चेति च। अथाध्वरयोः प्रतिगरोरात्सुरिमे जजमाना भद्रमेभ्यो जजमानेभ्यो भूतिति कल्याणमे वैतनमानुखियैर्वाचो वदति अथातोऽधीत्याधीत्य निराकरणं प्रतीकं मे विचक्षणं जिह्वा मे मधुजद्वचः कर्णाभ्यां भूरि विश्रुवे मा त्वग्गुहारिखीः श्रुतं मयि ब्रह्मणः प्रवचनमसि ब्रह्मणः प्रतिष्ठानमसि ब्रह्मकोशो सनिरसि शान्तिरस्य निराकरणमसि ब्रह्मकोशं मे विश वाचा त्वा पिदधामि वाचा त्वा पिदधामीति तिष्ठ प्रतिष्ठस्वरकर्णकण्ठ्यौ रसदन्त्यौष्ठ्यग्रहणधारणोच्चारणशक्तिर्मयि भवतु आप्यायन्तु मेऽङ्गानि वाक्प्राणश्चक्षुः श्रोत्रञ्जशो बलञ्जन्मे श्रुतमधीतं तन्मे मनसि तिष्ठतु तिष्ठतु। ॐ हकारं पञ्चमैर्युक्तमन्तस्थाभिश्च संयुतम् औरस्यन्तं विजानीयात् कण्ठ्यमाहुरसंयुतम् कण्ठ्यावहा विचुयशास्तालव्या ओष्ठजावुपू स्युर्मूर्धन्या दन्त्या ऋतुलसा स्मृताः। ए ऐ तु कण्ठतालव्या ओ औ कण्ठोष्ठजौ स्मृतौ अर्धमात्रा तु कण्ठ्यास्य देकारैकारयोर्भवेत् ओकारौकारयोर्मात्रा तयोर्विवृतसंवृतम् संवृतं मातृकज्ञेयं विवृतं करणं स्मृतम् घोषा वा संवृताः सर्वे अघोषा विवृताः स्मृताः स्वराणामूष्मणां चैव विवृतं करणं स्मृतम् तेभ्योऽपि विवृतो वेगौ ताभ्यामैचौ तथैव च अनुस्वारयमानां च नासिकास्थानमुच्यते अयोगवाहा विज्ञेया आश्रयस्थानभागिनः अलाबुवीणा निर्घोषो दन्त्यमूल्यस्वराननु यथा सौराष्ट्रिका नारी तक्रौ इत्यभिभाषते एवं रंगाः प्रयोक्तव्याः खे अराव इव खेदया रंगवर्णं प्रयुञ्जीरन्नोग्रसेत् पूर्वमक्षरं दीर्घस्वरं प्रयुञ्जीयात् पश्चान्नासिक्यमाचरेत् हृदये चैकमात्रार्धमात्रास्तु मूर्धनि माधुर्यमक्षरव्यक्ति पदच्छेदस्तु सुस्वरः धैर्यं लयसमर्थं च षडेते पाठका गुणाः गीति शीघ्री शिरः कम्पी तथा लिखितपाठकः अनर्थज्ञोऽल्पकण्ठश्च षडेते पाठकाधमाः उपांशुदष्टं तरितं निरस्तं निलम्बितं विद्गदितं प्रगीतं निष्पीडितं ग्रस्तपदाक्षरं च वदेन्नदीनं न तु सानुनास्यम् प्रातः पठेन्नित्यमुरस्थितेन स्वरेण शार्दूलऋतोपमेन मध्यन्दिने कण्ठगतेन चैव चक्राह्वसङ्कूचितसन्निभेन तारन्तु विद्यात् सवनं तृतीयं शिरोगतं तच्च सदा प्रयोज्यं मयूरहंसान्यभृतस्वराणां तुल्येन नादेन शिरोस्थितेन शङ्करं शाङ्करीं प्रादात् दाक्षीपुत्राय धीमते वाङ्मयेभ्यः समाहृत्य देवीं वाचमिति स्थितिः येनाक्षरसमाम्नाय मधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः त्रिनायानामाभिमुखानि श्रोतामिमां या इह पाठेत् प्रयाताश्च सदा द्विजाः स भवति धनधान्यपशु पुत्रकीर्तिमानातुलं च सुखं समाश्नुते दिवीति दिवीति हरिः ओम। देवदेवोत्तमा देवता सार्वभौमाखिलाण्डकोटि ब्रह्माण्डनायिका श्रीकृष्ण यजुर्वेद कृष्ण यजुर्वेद प्रिया कृष्ण यजुर्वेदमवधारय। वायवस्थो वायवस्थदेवो वस्सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे। त्र्यम्बकं यजामहे यजामहे त्र्यम्बकं यजामहे सुगन्धिं यजामहे त्र्यम्बकं यजामहे सुगन्धिं त्र्यम्बकमिति त्र्यम्बकं यजामहे सुगन्धिं यजामहे यजामहे सुगन्धिं पुष्टिवर्धनं सुगन्धिं यजामहे यजामहे सुगन्धिं पुष्टिवर्धनं पुष्टिवर्धनं सुगन्धिं पुष्टिवर्धनं सुगन्धिमिति सुगन्धिं पुष्टिवर्धनमिति पुष्टिवर्धनम्। उर्वारुकमिवेवोर्वारुकमुर्वारुकमिव बन्धनात् बन्धनादिवोर्वारुकमुर्वारुकमिव बन्धनात् बन्धनादिवेव बन्धनान् मृत्योर्बन्धनादिवेव बन्धनान् मृत्योर्बन्धनात् बन्धनान् मृत्योर्मुक्षीय मृत्योर्बन्धनात् बन्धनान् मृत्योर्मुक्षीय मुक्षीय मृत्योर्मुक्षीय मा मुक्षीय मृत्योर्मुक्षीय मा मुक्षीय मामृतादमृतान् मा मुक्षीय मामृतादमृतान् मा मामृतादित्यमृतात्। यो रुद्रो रुद्रो यो यो रुद्रो अग्नावग्नौ रुद्रो यो यो रुद्रो अग्नौ अग्नावग्नौ रुद्रो रुद्रो अग्नौ यो यो अग्नौ रुद्रो रुद्रो अग्नौ यः अग्नौ यो यो अग्नावग्नौ यो अप्सु यो अग्नावग्नौ यो अप्सु यो अप्सु यो यो अप्सु यो यो अप्सु यो यो अप्सु यः अप्सु यो यो ओप्सप्सु यवोषधीष्वोषधीषु यो ओप्सप्सु यवोषधीषु अप्सित्यप्सु यवोषधीष्वोषधीषु यो यवोषधीषु यो यवोषधीषु यो यवोषधीषु यः ओषधीषु यो यवोषधीष्वोषधीषु यो रुद्रो रुद्रो यवोषधीष्वोषधीषु यो रुद्रः यो रुद्रो रुद्रो यो यो रुद्रो विश्वा विश्वा रुद्रो यो यो रुद्रो विश्वा रुद्रो विश्वा विश्वा रुद्रो रुद्रो विश्वा भुवना भुवना विश्वा रुद्रो रुद्रो विश्वा भुवना विश्वा भुवना भुवना विश्वा विश्वा भुवना विवेश विवेश भुवना विश्वा विश्वा भुवना विवेश भुवना विवेश विवेश भुवना भुवना विवेश तस्मै तस्मा विवेश भुवना भुवना विवेश तस्मै आविवेश तस्मै तस्मा आविवेश विवेश तस्मै रुद्राय रुद्राय तस्मा आविवेश विवेश तस्मै रुद्राय आविवेशेत्या विवेश तस्मै रुद्राय रुद्राय तस्मै तस्मै रुद्राय नमो नमो रुद्राय तस्मै तस्मै रुद्राय नमः रुद्राय नमो नमो रुद्राय रुद्राय नमो अस्वस्तु नमो रुद्राय रुद्राय नमो अस्तु नमो अस्वस्तु नमो नमो अस्तु अस्त्वित्यस्तु। ओषधजः सगुं समोषधज ओषधजः संवदन्ते वदन्ते समोषधय ओषधयः संवदन्ते संवदन्ते वदन्ते वदन्ते सोमेन सोमेन वदन्ते सगुं संवदन्ते सोमेन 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 वदन्ते वदन्ते सोमेन सह सह सोमेन वदन्ते वदन्ते सोमेन सह सोमेन सह सह सोमेन सोमेन सह राज्ञा राज्ञा सह सोमेन सह राज्ञा सह राज्ञा राज्ञा सह सह राज्ञा राज्ञे निराज्ञा यस्मै करोति करोति यस्मै यस्मै करोति ब्राह्मणो ब्राह्मणो करोति यस्मै यस्मै करोति ब्राह्मणः करोति ब्राह्मणो करोति करोति ब्राह्मणः करोति करोति ब्राह्मणः ब्राह्मणस्तं ब्राह्मणो ब्राह्मणः। ब्राह्मणस्तगुं राजं राजं तं ब्राह्मण ब्राह्मणस्तगुं राजं राजं पारयामसि पारयामसि राजं राजं पारयामसि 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 हिरस्यस्य हिरहिरसि बुद्ध्निजो बुद्ध्निजोऽस्य हिरहिरसि बुद्ध्निजः असि बुद्ध्निजो बुद्ध्निजोऽस्यसि बुद्ध्निजो रौद्रेण रौद्रेण बुद्ध्निजोऽस्यसि बुद्ध्निजो रौद्रेण बुद्धियो रौद्रेण रौद्रेण बुद्धियो बुद्धियो रौद्रेणानीकेनानीकेन रौद्रेण बुद्धियो बुद्धियो रौद्रेणानीकेन रौद्रेणानीकेनानीकेन रौद्रेण रौद्रेणानीकेन पाहि पाहि अनीकेन रौद्रेण रौद्रेणानीकेन पाहि अनीकेन पाहि पाहि अनीकेनानीकेन पाहि मा पाहि अनीकेनानीकेन पाहि मा पाहि मा पाहि पाहि मा आग्ने ग्ने मा पाहि पाहि मा आग्ने पाहि मा आग्ने ग्ने पाहि पाहि मा आग्ने पिबृह्यग्ने पाहि पाहि मा आग्ने पिबृहि अग्ने पिबृहि पिबृह्यग्ने ग्ने पिबृहि मा पिबृह्यग्ने ग्ने पिबृहि मा पिबृहि मा पिबृहि पिबृहि मा पिबृहि पिबृहि मा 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 अग्निर्नः पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् नमासां विचक्षणं हरिरासं जुहोतन यस्य भान्ति रश्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वा सकृत्तिकाभिरभिसंवसानः अग्निर्नो देवः सुविते दधातु। स्वस्ति श्री देवदेवोत्तमा देवता सार्वभौम अखिलांड कोटि ब्रह्मांड नायका सामवेद प्रिया सामवेद सेवाम् अवधारय। ओम नमः सभाभ्य सभापतिभ्यश्चो नमः। ओम आ ओ राजा नमद्व रस्य रुद्रा ओ ता रा स तयजा अम रोदसी हो अग्निं पुरा तनयि त्रोरचितात् हिरण्य रूपामव साय कार्णुद्वा अधिपताय मित्रपताय क्षत्रपताय पपताय धनपताय नामा नमो नाय नमो नपतय एकाक्षाय चावपन्नादाय च नमो नमः। रुद्राय धीरसदे नमस्थिराय स्थिरधन्वने नमः प्रतिपदाय च पटरिणे च नमस्त्र्यम्बकाय च पर्दिने च नम आशायेभ्यश्च प्रत्याशायेभ्यश्च येभ्यश्च नमः क्रव्येभ्यश्च विरिम्भेभ्यश्च नमः संवृते च विवृते च आवज्यामि वदन्वनो विधे मन्युन्नयामसि मृडताः न इह अस्मभ्यं इडाभा यैदं विश्वं भूतं यो आह वाह आभित्वा शूरणो नुमो वा आदुग्धा इव धेनव ईशानमस्य जगतः स्वादृशा आईशा नमा इन्द्रा तास्तु शा ओ आह how us Om. यज्ञस्य गोढदधि प्रत्युष्टगं रक्ष प्रत्युष्ठा आराधय प्रेयभग दिशणा बर्हिरच्छ मनुना कृता स्वदया विचष्टाता वहन्ति कवयः पुरस्ताः देवेभ्यो जुष्टमिह बर्हिरासदे देवानां परिशोतमधि वर्षबद्धमधि देवबर्हिर्मात्मान्मङ्माचर्यः पर्वतैराध्यासमाच्छेत्ता देमारिषं देवबर्हिर्शतवर्षं विरोह सहस्रवर्षं रहेम संसृज पाहि संवृता आत्मा संभराम्यनित्यैरास्नासेन्द्राण्ये सन्नहनं कोशाले गृह्णिङ्ग्रद्धादेवास्तादिन्द्रश्चत्वा बाहुभ्यामुज्जच्छे बृहस्पते मूत्राहरामुर्वन्तरिक्षमन्विः देवं गममसि। हरि ओं स्वस्ति। देवता सर्वभौमाखिलाण्डकोटिब्रह्माण्डनायः सैवागमसहस्रप्रिया सैवागमसहस्रमवतारय। श्रीगुरुभ्यो नमः। पादेनाक्रम्य भूतं तदुपरि गुणितं पादमेकं निताय या कुर्वन् सर्वसप्तान् निजकटकमहि भागपाशां ऋषीणां यानं याज्ञानमुद्रां मुदभवकणिकां पुस्तकम् हस्तपद्मैः विप्रोराक्षितसुहृदमवगुरुं श्रीगुरु दक्षिणामूर्तिरीशः। सूर्याब्जानललोचनं मणिलसत्कोटीरहस्तं महा नागेन्द्रान्नसुन्दरं करयुगाम्बुजें कुशं पाशकं दन्तं लञ्जुललड्डुकञ्च ददकोम् अश्वद्वये मेकला मालालङ्कृतमध्यमं भुजमिलते यज्ञोपवीतं भजे। त्रिणयनमुखमेकं कोटिसूर्यप्रकाशं अभयहरिणडङ्कं शक्तिमालिङ्गमामे मकुटभुजगदिन्दों धारिणं व्याघ्रचर्मो धवलऋषभरूढं देवदेवं नमामि। बालार्कारुणपद्मपीठनिलयां वामादिशक्त्यावृतां येलागन्धिसुकन्तलां दिनयनां हेमां परालङ्कृतां वामे लम्बितदोर्लतां चुचरणां दक्षेत्करेन्दीवरां श्यामाम्बां शरसिन्धुचारुवदनां ध्याये क्षुभिनेक्षणां सिन्धूरारुणमिन्दुकान्तिवदनो केयूरहारादिभिः दिव्यैरावरणैर्भूसुपदनं स्वर्गादिसौख्यप्रदो अम्बोजाभयशक्तिकुक्कुटधरो रक्ताङ्गरागां सुखो सुब्रह्मण्य उपास्महे प्रणमता इष्टार्थसिद्धिप्रदौ रक्तज्वालजटाधरों शशिधरों रक्ताङ्गतेजोमयों। हस्ते शूलकपालौ लोकक्षरक्षाकरौ निर्वागनं सुनवागनं आनन्दकोलातरौ वन्दे पूतविशासनादनडुगुं क्षेत्रस्य पालं शिवौ युग्महररत्ननिवसव्यहरडङ्गौ वामहरमूरुपरि शान्तमुखमेयौ स्वेदभयभस्मधृतभस्मधृदेकौ शम्भुमय ध्यानमय भक्तध्वनिचण्डौ शिवाय नमः। देवदेवोत्तम देवता सार्वभौम वैखानसागमप्रिय वैखानसागभक्मवधारय सौतस्मात्पादिकं कर्मनिकलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विघ्नसे नमः। नारायणं सकबलं सकलाबलेन्द्रं वैखानसं मम गुरुं निगमागमेन्द्रं भृग्वत्रिकाश्यपमरीचमुखान् मुनीन्द्रान् सर्वानहं कुलगुरून् प्रणमामि मूर्ध्ना। निखिलमुनिजरण्ये नैविचारण्ये सकलजगत्कारणश्रीमन्नारायणाज्ञाकृतनित्यवासं सकलकल्याणगुणावासं शारदाम्बुदशारदसुधाकरमुक्ताहारस्फटिककान्तिकमनीयगात्रं कमलदलनेत्रं जाम्बूनदाम्बरपरिवृतं दृढव्रतं भृग्वत्रिकश्यपमरीचमुख प्रमुखयोगिपुङ्गवसेवितं निगमागममूलदैवतं निजचरणसरजविनत जगदुदयकरकुरुशेषयं सुतिस्मृतिपुराणोदितवैभवातिशयं स्वसन्तति सम्भव सम्भर वसुन्धरा पुन्दारकवृन्द विनित विमर्धन विचक्षण दण्डधरं शङ्खचक्रधरं नारद पराशर व्यास वसिष्ठ सुरसुकहौरकादि बोधाजनादि महर्षि संस्तुत सच्चरित्रं दिव्याकलत्रं नवरत्नमय हेमाभरणधारणानेकसहस्रकिरण प्रकाशं तपस्विकुलाधीशं निरन्तर जोगुष्यमान ऋग्यजस्सामाधर्मणगण विराजमानं कुशध्वज शोभमानं रमा रमणचरण समाराधन स्वरूप समूर्तामूर्त सप्ततन्तु विधान भक्तारं समस्त्रशास्त्रकर्तारं परमपुरुष पदपङ्कजं पूजक द्विजगुरग परिपालकं पद्मालया बालकं बोधाजनादिभिर्वन्दित महिमाधिकार कल्पसूत्र प्रवक्तारं मन्मादिभिः सेवित महिमाधिकार वैदिकागमकर्तारं निजकृत दिव्यसूत्र समुदितासेन पुरुषार्थप्रद वैदिकमार्गं निराकृत वेदेतरमार्गं शरदिन्दुबिम्बरमणीयवदनं योगज्ञानार्थवदनं श्रीपतिध्यानावाहन समाराधन स्थापन प्रतिष्ठा सम्प्रोक्षण महोत्सव कर्मनिष्ठ शिष्टभूसुर प्रबल सरोरुह दिवाकरं दयाकरं हरिदत्त सुधारस जानिताहर्ष परवश दिव्यवपुषं पुराणपुरुषं वक्षस्थल विराजमान कनकयज्ञोपवीतं दक्षप्रमुख समब्रह्मसेवितं विष्णुकलावतरणं कृष्णमुखवाहनं सत्त्वगुणप्रदानं सकलजगन्निधानं कुन्दमन्दहासं कोमलाभ्यासवासं तिलकुसुमसुवासं करुकर्षनिरासं श्रीशास्त्रदामरपुष्परस षट्पदायमान श्रीवैखानसं श्रीवैखानसं साष्टाङ्गमेव मम सम्पत्पदे साम्प्रतमहं अभिवादयाम्यभिवादयामि। हरिः ओं स्वस्ति। देवदेवोत्तमा देवता सार्वभौम द्राविड वेद प्रिया द्राविड वेद मवरारय दिव्य प्रबंध मवरारय மாமா இருக்காரு வாங்க. வங்கக்கடல் இல்லை என்ன அகலகில்லை இறையமென்று பலமேர் மங்கை உரமார்பா நிகிரல் புகழா உலகமூன்றுடையாய் என்னை ஆழ்வானே நிகிரமர முனைக்கணங்கள் பிரம்பம் திருவேங்கடத்தானே புகழ நின்றால் அடியேன் உன்னடிக்கே அமர்ந்து புகுந்தேனே. அகலகில்லே நிலையமே அலமேல் மங்கவுரை மார்ப நிகரல் புகழாய உலகமுண்டுடைய என்னை ஆழ்வானே. நிகிலிரமர முனைக்கணங்கள் விரம்பம் திருவேங்கடத்தானே புகழ நின்றால் அடியேன் உன்னடிக்கேள் அமர்ந்து புகுந்தேனே. அடிக்கேள் அமர்ந்து புகுந்து அடியார் வாழ்மின் நிரல் எடுக்கும் படிக்கேடில்லா பெருமானே பழனக்குருகூர் கடகோபன் முடிப்பான் சொன்னவாயிருத்து திருவேங்கடத்திற்கு வைபுத்தம் பிடித்தார் பிடித்தார் வீத்தறிந்து பெரியவானுழல் நிலாவுவரே. அடிக்கேடமர்ந்து புகுந்து அடியார் வாழ்மின் நிரல் கெடுக்கும் படிக்கேடில்லா பெருமானே பழனக்குருகூர் சடகோபன் முடிப்பான் சொன்னவாயிருத்து திருவேங்கடத்திற்கு வைபத்தம் பிடித்தார் பிடித்தார் வீற்றறிந்து பெரியவானுடவரே. ஹரி ஓம் சஸ்தி. சிவாய திருச்சிற்றம்பலம். இடியதன் ஒரு உமை கொலமிகு கரியது வடிகொடுத்தன தடி வழிபடும் அவர் இடர் படிபடும் வழிபத அருணிழல் மிகு கொடை வடிவினல் பயில் வலி வலமுறை இறையே. அம்மையே அப்பா ஒப்பிலாமணியே அன்பினில் விளைந்தாரமதே பொய்மையே பெருக்கிப் புழுதனை சுருக்கும் புழுத்தனேம் புலையனேந்தமக்கு செம்மையே ஆய சிவபதம் அளித்த செல்வமே சிவபெருமானே யான் உனை தொடர்ந்து சிக்கனப் பிடித்தேன் எங்களிருந்து அறுவது இனிதே. தனம் தரும் கல்வி தரும் ஒரு நாளும் தளர்வறியா மனம் தரும் தெய்வ வடிவம் தரும் நெஞ்சில் வஞ்சமில்லார்க்கு இனம் தரும் நல்லன எல்லாம் தரும் அன்பர் என்பவர்க்கே கனம் தரும் பூங்குழலால் அபிராமி கடைக்கண்களே. நான் ஏனோ தவம் செய்தேன் சிவாய நமயனப் பெற்றேன் தேனாய் இன் அமுதமாய் தித்திக்கும் சிவபெருமானே தானே எனது உள்ளம் புகுந்து அடியோனுக்கு அருள் செய்வாய். சிவசிவ திருச்சிற்றம்பலம். ஓம் சஸ்தி. ஸ்தோத்திரம் சொல்லல, ஸ்தோத்திரம் திருப்புகழ். தேவதேவ தேவ திருப்புகழ் படிக்கிறேன்னு சொன்னேன். இல்லை கணம் சொல்லணுமா முதல்ல வேதம் ஒரு நிமிஷம் சேதுரா. श्रोतुमिच्छन्ति वा? ओके, एवं वा? छोटा सा बोल दीजिए दो लाइन का। Pandit Shastri ji will, Sandeep Shastri ji will do a small rendition of Ganaparayana. Shukla Yajurveda Ganaparayana. Hari Om Ambe Ambike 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 Balike Balike Bike Bembe Ambike Balike. अम्बिकेम्बालिकेम्बालिकेम्बिकेम्बालिके ननाम्बालिकेम्बिकेम्बिकेम्बालिके अम्बालिके ननाम्बालिकेम्बालिके नमामानाम्बालिकेम्बालिके नमा नमामान नमानयति नयति मामा नमानयति मानयति नयति मामा नयति कः को नयति मामा नयति कः को नयति नयति कश्चन च न कः नयति नयति कश्चन कश्चन च न कः कश्चन शनेति च न सहस्रस्य शवाको अशवाकाः सहस्रस्ति सहस्रस्य शवाकाः सुभद्रिकाग्गो सुभद्रिका मश्वकाः सहस्रस्ति सहस्रस्य शवाकाः सुभद्रिकाम्मा अश्वकाः सुभद्रिकाग्गो सुभद्रिका मश्वाको अश्वकाः सुभद्रिकाङ्गां पीलवासिनीं पीलवासिनीको सुभद्रिका मश्वको अश्वकाः सुभद्रिकाङ्गां पीलवासिनीं सुभद्रिकाङ्गां पीलवासिनीं पीलवासिनीको सुभद्रिका गो सुभद्रिकां काम्पीलवासिनीं सुभद्रिकामिति सुभद्रिकां काम्पीलवासिनी।